ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्यजेन सविता रथेन देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् कद्रुद्राय प्रचेतसे मीढुष्टमाय तव्यसे वोचे मशन्तमगो हृदे ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वती स्योना पृथिवी भवान् रक्षरा निवेशनी यच्छानश्चर्म सप्रथाः क्षेत्रस्य पतिना वयगुंहितेनेव जयामसि गामश्वं पोषयित्वासनो मृडातीदृशे ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टा पूर्ते सगुंसृजेथा मयञ्च पुनः कृण्वग्स्त्वा पितरञ्जुबानमन्वातागुंसीत्वजितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुंसुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् ॐ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवसर्त प्रजा ततदस्मासु द्रविणन्धेहि चित्रम् ब्रह्मजज्ञानम् प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवः इन्द्रं वो विश्वतः परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ शुक्रं ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासी विश्वाहिमाया अवसि स्वधावो भद्राते पूषण्यहरातिरस्तु इन्द्राणी मासु नारिषु सुपत्नीमहमश्रवो न ह्यस्या अपरञ्च न जरसा मरते पतिः इन्द्रमरुत्व इह पाहि सोमं यथा शार्याते अपि बस्सु तस्या तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः ॐ शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः
शंवातो वात्वरपा अपश्रिधः यमाय सोमगुं सुनुत यमाय जुहुता हविः यमगुंह यज्ञो गच्छत्यग्निदूतो अरङ्कृतः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गुस्यामपतयोरयीनाम् ॐ कजानश्चित्र आभुवदूती सदा वृधः सखा कया शचिष्ठया वृता आयङ्गौः पृश्निरक्रमी दशनन्मातरम् पुनः पितरम् च प्रजन्सुवः नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः सचित्रचित्रम् चितयन्तमस्मे चित्रः क्षत्रचित्रतमम् वयोधाम् चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृह्णते युवस्वा ब्रह्मा देवानाम् पदवीः कवीणाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्राणागुस्वधितिर्वणा नागुं सोमः पवित्रमत्येतिरेभन्